ब्रह्मचारीष्ठंश्चरतिरोदसी उभे तस्मिन् देवः संवर्णको भवन्ति प्रदाधारपथिरीम् दिवम् च साहाचार्याम् तपसातिपत्ति ब्रह्मचारिणम् पितरो देवजनाः पृथग्देवाः संयन्ति सर्वे जन्धर्वाणे नमन्वाहारत्रयस्त्रिंशत्रिशताश्रत्सहस्रात् सर्वान् सदेवाम् तपसातिपत्ति आचार्य उपनयमानो ब्रह्मचारिणम् कृते गर्भवन्तः सम्रात्रेः चित्र उदरे विभक्तितम् जातम् दष्टोमभिषम् जन्देवाः इयम् सवित्रेभिरीत्योद्वितीयोतान्तरिक्षम् समिधाः प्रणाति ब्रह्मचारी समिधामेकनजाश्रमेण लोकाम् तपसातिपत्ति पूर्वो जातो ब्रह्मणो ब्रह्मचारी धर्मम् वदानस्तपतो गच्छते तस्माज्जातम् ब्राह्मणम् ब्रह्मज्येष्ठम् देवाश्च सर्वे अमृतेन साकम् ब्रह्मचार्येति समिधातमिद्रष्टाश्रम्वदानो दीक्षितो दीर्घश्मश्रुः ससज्जरेति पूर्वस्मादुत्तरम् समुद्रम् लोकान् सङ्गृह्य मुहोराचरिकृत ब्रह्मचारी जनयन् ब्रह्मापोलोकम् प्रजापतिम् परमेष्ठिनम् विराजम् सर्वो भूत्वा अमृतश्चयो रामिन्द्रो भूत्वा नो राम सदर्हा आचार्यस्तदक्षरनभासी उदरे दिवे उर्वीगम् धीरे पृथिवीम् दिवम् च ते रक्षति तपसा ब्रह्मचारी तर्मिम् देवाः सम्मानसो भवन्ति इमाम् भूमिम् पृथिवीम् ब्रह्मचारी भिक्षामाजभारप्रसर्वो दिवम् च ते कृत्वा समिधामुपास्ते सयोरार्पीता भुवनानि विश्वाः अर्वादन्यः परो अन्यो दिवःपृच्छाद्गुहाः विहीहीतौ ब्राह्मणस्य तौ रक्षति तपसा ब्रह्मचारी केवलम् कृते ब्रह्मविद्वान् अर्वादन्यहितो अन्यः पृथिव्या अग्निसमेतो नवधीनन्तरे अयोश्रयन्ते लक्ष्मणोऽधिदृढास्थानातिष्ठति तपसा ब्रह्मचारी परिच्छन्दम् समयम् नरोणश्रीतिङ्गो बृहच्छेपोनुभूजभार ब्रह्मचारी विंशति कालो एकपृथिव्याम् तेन जीवन्ति प्रतिदर्शनः अग्नौ सूर्ये चन्द्रमादिमा परिष्वन् ब्रह्मचार्या आप्सु समिधमादधाति राधाः मध्येम् विमृतगभ्रेदनम् पितारामाज्यम् पुरुषो वर्गमापाः आचार्योः मृत्युर्वरुणस्वमबोधगरपराः जीवोलाः आसन् सर्वाः नष्टैरम् वा आराधनम् केवलमाचार्योः भूत्वा वरुणो निष्ठप्रजापतौ तद्ब्रह्मचारी प्रायच्छस्वान् मित्रो अध्यात्मनः आचार्योः ब्रह्मचारी प्रजापतिः प्रजापतिर्विराजति विराजिन्द्रो भवद्भिः ब्रह्मचर्येण तपसा राजाः राष्ट्रम् विरक्षति आचार्योः ब्रह्मचर्येण ब्रह्मचारिण विच्छते ब्रह्मचर्येण कन्याः युवानम् विन्दते पतिम् अनर्वान् ब्रह्मचर्येणाश्वो घासम् जिहीषति ब्रह्मचर्येण तपसा देवा मृत्युमपाहन्धर इन्द्रो ब्रह्मचर्येण देवेभ्यः आराधरत् ओषधयो भूतभव्यमहोरात्रे वनस्पतिः संवत्सरसहस्रभिष्टे जाता ब्रह्मचारिणः पार्थिवादिन्याः प्रचलारण्या ग्राम्याश्च ये आक्षाः पक्षिणश्च एते जाता ब्रह्मचारिणः पृथक् सर्वे प्राजापत्याः प्राणानात्मतो बिभ्रति तान् सर्वान् ब्रह्म रक्षति ब्रह्मचारिण्याभृतम् देवानामेतत्त्वरिशोधमनभ्यारोढम् चलति रोचमानम् तस्माज्जातम् ब्राह्मणम् ब्रह्मज्येष्ठम् देवाश्च सर्वे अमृतेन साकम् ब्रह्मचारी
तस्मिन् देवाधिविश्वे नमोताः प्राणापानो जनयन्नाज्ञानम् वाचम् मनोहृदयम् ब्रह्मवेदाम् चक्षुश्रोत्रम् यजोः अस्मासु देह्यम् ब्रह्मेतो लोहितमुदरम् सानिलम् ब्रह्मजाये सानिलस्य पृष्ठे तमोः तिष्ठत्तप्यमानः समुद्रे